महावीरतान्त्रः इटावा जनपदेः लाङ्कुरुग्रामेः माघमासे शुक्लपक्षेः सप्तम्यां पातरः अष्टम्यां तदोद्वासरेः भामवासरे एवं पञ्चाशद्गणविशेषेण जन्मान्तरः अमुक अमुक गोत्रः अमुक अमुक नामाः। सब लोग अपना अपना नाम ले ले। शर्माहम सपत्निकोहम सापरिवारोहम सकल शास्त्र श्रुति स्मृति वेदोक्त प्राणोक्त स्वफल प्राप्त्यर्थम दैहिक दैविक भौतिक त्रिविध तापोप समनार्थः तथा च श्रीमदः भागवत पाठ पूर्णः तथा च श्री यज्ञ नारायण भगवान देवता पाठ हवन कर्मणि आहम कारिष्ये। सब लोग अपने अपने सामने छोड़ दें। ओम गणानां प्रियाणां भवामहे जानिगर्भधामात्मजातमिदं मा स्वाहा। सुरासुरं कर्मिराचिवार्सेनं महासेनं महावीरं शिवार्पणं स्वाहा। कुमारं कुशलं कोप्यं वदान्यं च महारथं तेर्यातोयं च देवं च शिवार्पणं स्वाहा। धर्मकरणं ललाटाक्षं पञ्चवट्टं सदाशिव अशेषपापसंहारं स्वाहा। नीलकण्ठं जगद्यन्नं दीनानाथ महेश्वर महापापहरं शम्भो स्वाहा। कर्पूरकुन्दधवलं नारकर्णावतारकं करुणार्थं सिन्धुं च स्वाहा। महादेवं महात्मानं भुजङ्गदिवकपङ्कजं स्वाहा। भूतेशं खण्डपरुषं वामदेवं पिनाकिनां स्वाहा। कालेकलं विरूपाक्षं नीलकण्ठं भक्तवत्सलं स्वाहा। कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं स्वाहा। तां प्रियं सर्वमयं भस्मोद्वादिलितगृहं स्वाहा। दारिद्र्यदुःखहरणं रविचन्द्रोन्नलेक्षणं स्वाहा। सर्वलोकगुरुं कालं सर्वलोकावरप्रभं स्वाहा। मन्त्रमधोद्धरं शैवं सर्वभरग परात्परां स्वाहा। तेजोमयं महाभीमं उमेशं भस्मलेपनं स्वाहा। मञ्जीरार्वादिविलं सुभदं क्षणनक्षितं स्वाहा। निरामय निराधारं निसर्गं निष्पञ्चकं स्वाहा। सर्वलोकैकपितरं सर्वलोकैकमातरं स्वाहा। अरुणं वामनातारं वास्तवं चैवास्तवं स्वाहा। हरिकेशं सनीदीशं उच्चैघोषं सनातनं स्वाहा। कुमारं कुशलं कोप्यं वदान्यं च महारथं स्वाहा। सच्चिदानन्दरूपाय विष्णुसत्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः स्वाहा। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा। या देवी सर्वभूतेषु अनेकरूपेण संस्थिता नमस्तस्यै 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 नमः स्वाहा। या देवी सर्वभूतेषु ज्ञानरूपेण संस्थिता नमस्तस्यै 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 स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाभुवभु चायो हौं ॐ स्वाहा। ॐ स्वाशीर्घा पुरुषः सहस्राक्षा सहस्रपाद सभूमिगुं सर्वदा सङ्कुलं मा स्वाहा। पुरुष एवेदगुं सर्वं यद्भूतं यस्य मा स्वाहा। उदावृतस्य सानोऽयन्नेनाधिरोहति। एतावानस्य महिमातो ज्यायास्य पुरुषः स्वाहा। एतावानस्य महिमातो ज्यायास्य पुरुषः पादोऽस्मि भूतानि त्रिपादस्यावसन्ति स्वाहा। त्रिपादोऽसि पुरुषः पादोऽस्येह भवत्पुनः स्वाहा। ततो विपुङ्गकामस्य सनानसने अभि स्वाहा। ततो विराट जायते विराजो अधिपूरुषा स जातो अत्यार्चसत्याघोमथो पुरा स्वाहा। स्वाहा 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 स्वाहा। सब लोग आसन के नीचे प्रणाम करके उठ जाए। चलिए चावल ले लें और दक्षिणा रख के संकल्प करें। चलिए ओम विश्वः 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 भर्गो महापुरुषः विश्वराज्ञा प्रवर्मानस्तः तिरुराधेतिरित्वेतवारग्नमे वैदुरन्त्रिबन्धास्यन्तान्त्रेः इटावाजनपदे लौङ्गग्रामे गोत्रामुखनामाहम् अपना अपना नाम लिखे सर्वाहम् तथा च श्रीमद्भागवत पाठ ज्ञान हवन कर्मणि अहम कार्यस्ये। छोड़ दीजिए अपने सामने। चलिए हरि ओम गणानान्तारविदुगुंघवामहे प्रियाणान्ताप्रियविदुगुंघवामहे सोममाहं जानकीर्धमात्मजानकीर्धम्मा स्वाहा। ॐ गङ्गणपतये स्वाहा। ॐ अम्बे अम्बिके अम्बालिके नमाने दिगशिनः काम्बलीनवासिनीम्मा स्वाहा। ॐ आकर्षणेन स्वावतमानो निवेशयन्नामृतं हिरण्येन सविता रथेना देवो याति वसन्ना स्वाहा। ओम इमं देवा सदनगुं समग्रं महेते चक्राय महेते ज्येष्ठाय महेते ज्ञानद।